प्रिय दर्शकों नमस्कार साल की सबसे बड़ी एकादशी जिसे हम उत्पन्ना एकादशी के नाम से जानते हैं उत्पन्ना एकादशी के दिन से ही एकादशी व्रत का प्रारंभ होता है जो भी भक्त पहली बार एकादशी का व्रत प्रारंभ करते हैं वो आज से आरंभ कर सकती हैं आज की इस वीडियो में हम भगवान विष्णु जी का बहुत ही प्रभावशाली पाप प्रसमन स्त्रोत्र का पाठ लेकर के आए हैं आइए पाठ शुरू करते हैं पाठ आप अवश्य सुने पापप्रशमनस्तोत्रं पुलस्त्य उवाच नमस्तेऽस्तु जगन्नाथ देवदेवनमोऽस्तु ते वासुदेवनमस्तेऽस्तु बहुरूपनमोऽस्तु ते एकशृङ्गनमस्तुभ्यं नमस्तुभ्यं ऋषाकपे श्रीनिवास नमस्तेस्तु नमस्ते, नमस्ते भूतभावना विश्वक्सेन नमस्तुभ्यं नारायण नमोस्तु ते ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोस्तु ते यज्ञध्वज नमस्तुभ्यं धर्मध्वज नमोऽस्तु ते तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज वरेण्यविष्णो वैकुण्ठ नमस्ते पुरुषोत्तम नमो जयन्त पराजित कृतावर्त महावर्त महादेव नमोऽस्तु ते अनाद्याद्यन्तमध्यान्त नमस्ते पद्मजाप्रिया पुरञ्जय नमस्तुभ्यं शत्रुञ्जय नमोऽस्तु ते शुभञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय सृष्टिगर्भनमस्तुभ्यं शुचिश्रवः पृथुश्रवः नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः नमः कमलनेत्राय कालनेत्राय ते नमः कालनाभनमस्तुभ्यं महानाभनमो नमः वृष्टिमूलमहामूलमूलावासनमोऽस्तु ते धर्मावास जलावास श्रीनिवास नमोस्तुते ते धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः सेनाध्यक्ष सेना नमस्तुभ्यं कालाध्यक्ष नमोऽस्तु ते गदाधर श्रुतिधर चक्रधारिन् श्रीयोधर वनमालाधर हरे नमस्ते धरणीधर आर्चिषेण महासेन नमस्ते स्तु पुरुष्टुत बहुकल्पमहाकल्प नमस्ते कल्पनामुख सर्वात्मन् सर्वगविभो विरिञ्चे श्वेतकेशव नीलरक्तमहानील अनिरुद्धनमोऽस्तु ते द्वादशात्मककालात्मन् सामात्मन् परमात्मक व्योमकात्मकसुब्रह्मन् भूतात्मक नमोस्तु ते हरिकेशमहाकेश गुडाकेश नमोऽस्तु ते मुञ्जकेशहृषिकेश सर्वनाथ नमोऽस्तु ते सूक्ष्मस्थूलमहास्थूल महासूक्ष्मशुभङ्कर महा श्वेतपीताम्बरधर नीलवासनमोऽस्तु ते कुशेशय नमस्तेस्तु पद्मेशय जलेशय गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिया अधोक्षज नमस्तुभ्यं शिरध्वज जनार्दन वामनाय नमस्तेस्तु नमस्ते, नमस्ते, नमस्ते मधुसूदन सहस्रशीरसाय नमो ब्रह्मशीर्षाय ते नमः नमः नमाह सहस्रनेत्राय सोमसूर्यानलेक्षण नमश्चार्थवशिरसे महाशीर्षाय ते नमः नमस्ते धर्मनेत्राय महानेत्राय ते नमः नमः नमाह सहस्रपादाय सहस्रभुजमन्यवे नमो यज्ञवराहाय महारूपाय ते नमः नमस्ते विश्वदेवाय विश्वात्मन् विश्वात्मन्विश्वसम्भव विश्वरूप स्तु त्वत्तो विश्वमभूदिदं न्यग्रोधस्त्वं त्वं मूलकुसुमार्चितः स्कन्धपत्राङ्कुरलता पल्लवाय नमोऽस्तु मूलं ते ब्राह्मणा ब्रह्मन् स्कन्धस्ते क्षत्रियाः प्रभो वैश्याः शाखादलं शूद्रा वनस्पते नमोऽस्तु ते ब्राह्मणाः साग्नयोर्वक्त्राः दोर्दण्डाः सायुधा नृपाः शूद्राश्चपादतः नेत्राद्भानुरभूतुभ्यं पद्भ्याम्भुः श्रोत्रयोर्दिशः नाभ्याह्यभूदन्तरिक्षं शशाङ्को मनसस्तव प्राणाद्वायुः समभवत् कामाद्ब्रह्मापितामहः क्रोधात्रिनयनो रुद्रः शीर्ष्णोर्दौः समवर्तत इन्द्राग्निवदनात्तुभ्यम् पशवो मलसम्भवा ओषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते पुष्पहास नमस्तेस्तु महास नमोऽस्तु ते ओङ्कारस्त्वं वषट्कारो वौषटत्वं च स्वधासुधा स्वाहाकार नमस्तुभ्यं हन्ताकार नमोऽस्तु ते सर्वाकारनिराकार वेदाकारनमोऽस्तु ते त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः नमः सहस्रधाराय शतधाराय ते नमः भूर्भुवः स्वस्वरूपाय गोदायामृतदायिने सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः ब्रह्मेशाय नमस्तुभ्यं ब्रह्मादे ब्रह्मरूपधृक्परब्रह्मनमस्तेऽस्तु शब्दब्रह्मनमोस्तु ते विद्यास्त्वं वेदरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते होताहोमश्चभ्यं च होयमानश्च हव्यवाट् पाता पोता च पूतश्च पावनीयश्च ॐ नमः हन्ता चाहन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्यज्ञो विश्वधार्यसे शृक्ष्रुवौ परधामासे कपालोलुखलोरणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा यज्ञस्त्वं यजमानस्त्वम् ईड्यस्त्वमसि याजकः ज्ञानं ध्येयो ध्यातासि चेश्वरः स्वरः ध्यानयोगश्च योगे च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते ब्रह्मा होता तथोद्गाता शामयूपोथ दक्षिणा दीक्षा त्वं त्वं पुरोडासस् त्वं पशुः पशुवाह्यसे गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निरयनः सहस्रार्केन्दुरूपवान् द्वादशारोथसण्डाभिस्त्रिव्यूहोद्वियुगस्तथा कालचक्रो भवानीशो नमस्ते पुरुषोत्तम पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोथ ब्रह्मेशः सूर्यशस्त्वं नमोऽस्तु ते अश्ववक्त्रो महामेधाः शम्भुः शुक्रः प्रभञ्जनः पित्रावरुणमूर्तिस्त्वममूर्तिरनघः परः प्राग्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते महापातकः त्वं उपपातकः तथा अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः फलश्रुतिः इत्येतत्परमं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुने केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके उपशान्तस्तथा जातो रुद्रः पापवसात्ततः एतत्पवित्रं त्रिपुरघ्नभासितं पठन्नरो विष्णुपरो महर्षि विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरैः प्रसिद्धैः कुलस्त्य उवाच नमस्तेऽस्तु जगन्नाथ देवदेव नमोऽस्तु ते वासुदेवनमस्तेस्तु बहुरूपनमोस्तु ते एकशृङ्गनमस्तुभ्यं नमस्तुभ्यं ऋषाकपे श्रीनिवासनमस्तेस्तु नमस्ते भूतभावन विश्वक्षेन नमस्तुभ्यं नारायण नमोस्तु ते ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोस्तु ते यज्ञध्वज नमस्तुभ्यं धर्मध्वज नमोऽस्तु ते तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज वरेण्यविष्णो वैकुण्ठ नमस्ते, नमस्ते पुरुषोत्तम नमो जयन्तविजय जयानन्तापराजित कृतावर्त महावर्त महादेव नमोऽस्तु ते अनाद्याद्यन्तमध्यान्त नमस्ते पद्मजाप्रिया पुरञ्जय नमस्तुभ्यं शत्रुञ्जय नमोऽस्तु ते शुभञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय नमस्तुभ्यं शुचिश्रवः पृथुश्रवः नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः नमः कमलनेत्राय कालनेत्राय ते नमः कालनाभनमस्तुभ्यं महानाभनमो नमः वृष्टिमूलमहामूलमूलावास नमोऽस्तु ते धर्मावास जलावास श्रीनिवास नमोऽस्तु ते धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः सेनाध्यक्ष नमस्तुभ्यं कालाध्यक्ष नमोऽस्तु ते श्रुतिधर चक्रधारिन् श्रियोधर वनमालाधर हरे नमस्ते धरणिधर आर्चिसेन महासेन नमस्ते स्तु पुरुष्टुत महाकल्प नमस्ते कल्पनामुख सर्वात्मन् सर्वगविभो विरिञ्चे श्वेतकेशव नीलरक्तमहानील अनिरुद्ध नमोऽस्तु ते द्वादशात्मककालात्मन् सामात्मन् परमात्मक व्योमकात्मकसुब्रह्मन् भूतात्मक नमोऽस्तु ते हरिकेशमहाकेश गुडाकेश नमोस्तु ते मुञ्जकेशहृषिकेश सर्वनाथ नमोस्तु ते सूक्ष्मस्थूलमहास्थूल महासूक्ष्मशुभङ्कर श्वेतपीताम्बरधर नीलवास नमोस्तु ते कुशेशय नमस्तेस्तु पद्मेशय जलेशय गोविन्दप्रीतिकर्ता च हंस पीताम्बरप्रिय अधोक्षज नमस्तुभ्यं वामनाय नमस्ते स्तु नमस्ते मधुसूदन नमो ब्रह्म ते नमः नमः सहस्रनेत्राय सोमसूर्यानलेक्षण नमश्चार्थवशिरसे महाशीर्षाय ते नमः नमस्ते धर्मनेत्राय महानेत्राय ते नमः नमः सहस्रपादाय सहस्रभुजमन्यवे नमो यज्ञवराहाय महारूपाय ते नमः नमस्ते विश्वदेवाय विश्वात्मन्विश्वसम्भव विश्वरूप नमस्ते त्वत्तो विश्वमभूदिदं न्यग्रोधस्त्वं त्वं मूलकुसुमार्चितः स्कन्धपत्राङ्कुरलता पल्लवाय नमोऽस्तु ते मूलं ते ब्राह्मणा ब्रह्मन् स्कन्धस्ते क्षत्रियाः प्रभो वैस्याः शाखादलं शूद्रा वनस्पते नमोऽस्तु ते ब्राह्मणाः साग्नयोर्वक्त्राः दोर्दण्डाः सा युधा नृपाः पार्शाद्दिशश्चोर्युगज्जाताः शूद्राश्चपादतः नेत्राद्भानुरभूतुभ्यं पद्भ्याम्भुः श्रोत्रयोर्दिशः नाभ्या ह्य भूदन्तरिक्षं शशाङ्को मनसस्तव प्राणाद्वायुः समभवत् कामाद्ब्रह्मापितामहः क्रोधात्रिनयनो रुद्रः शीर्ष्णोर्दौः समवर्तत इन्द्राग्निवदनात्तुभ्यं पशवो मलसम्भवा ओषध्यो रोम सम्भूता विराजस्त्वं नमोऽस्तु ते पुष्पहास नमस्तेस्तु महास नमोऽस्तु ते ओङ्कारस्त्वं वषट्कारो वौसटत्वं च स्वधा स्वधासुधा स्वाहाकार नमस्तुभ्यं हन्ताकार नमोऽस्तु ते सर्वाकारनिराकारवेदाकार नमोऽस्तु ते त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः नमः सहस्रधाराय शतधाराय ते नमः भूर्भुवः स्वस्वरूपाय गोदायामृतदायिने सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः ब्रह्मेशाय नमस्तुभ्यं ब्रह्मादे ब्रह्मरूपधृक् परब्रह्म नमस्तेऽस्तु शब्दब्रह्म नमोऽस्तु ते वेदरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते होता होमश्च हव्यं च होयमानश्च हव्यवाट् पाता पोता च पूतश्च पावनीयश्च ॐ नमः हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्यज्ञो विश्वधार्यसे शृक्ष्रुवौ परधामासे कपालोलुखलो रणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा यज्ञस्त्वं यजमानस्त्वम् ईड्यस्त्वमसि याजकः ज्ञाताग्नेयस्तथा ज्ञानं ध्येयो ध्यातासि चेश्वरः ध्यानयोगश्च योगे च गतिर्मोक्षो धृतिः सुखम् योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते ब्रह्मा होता तथोद्गाता श्यामयूपोथ दक्षिणा दीक्षा त्वं त्वं पुरोडासस् पशुः गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निरयनः सहस्रार्केन्दुरूपवान् द्वादशारोथषण्डाभिस् त्रिव्यूहो द्वियुगस्तथा कालचक्रो भवानीशो नमस्ते पुरुषोत्तम पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोऽथ ब्रह्मेशः सूर्यशस्त्वं नमोऽस्तु ते अश्ववक्त्रो महामेधाः शम्भुशुक्रः प्रभञ्जनः पित्रावरुणमूर्तिस्त्वमूर्तिरनघः परः प्राग्वंशकायो भूतादिर्महाभूतोच्युतोः त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते महापातकः त्वं च उपपातकः तथा अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः फलश्रुतिः इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुने केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके उपशान्तस्तथा जातो रुद्रः पापवसात्ततः पवित्रं त्रिपुरघ्नभासितं पठन्नरो विष्णुपरो महर्षि विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरैः प्रसिद्धैः पुलस्त्य उवाच नमस्तेस्तु जगन्नाथ देवदेव देवदेवनमोऽस्तु ते नमस्तेस्तु बहुरूपनमोऽस्तु ते एकशृङ्गनमस्तुभ्यं नमस्तुभ्यं ऋषाकपे श्रीनिवास नमस्तेस्तु नमस्ते भूतभावना विश्वक्षेन नमस्तुभ्यं नारायण नमोस्तु ते ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोस्तु ते यज्ञध्वज नमस्तुभ्यं धर्मध्वज नमोऽस्तु ते तालध्वज नमस्ते गरुडध्वज वरेण्यविष्णो वैकुण्ठ नमस्ते, नमस्ते पुरुषोत्तम नमो जयन्त विजय कृतावर्त महावर्त महादेव नमोऽस्तु ते अनाद्याद्यन्तमध्यान्त नमस्ते पद्मजाप्रिया पुरञ्जय नमस्तुभ्यं शत्रुञ्जय नमोऽस्तु ते शुभञ्जय नमस्तेऽस्तु नमस्तेस्तु धनञ्जय सृष्टिगर्भनमस्तुभ्यं शुचिश्रवः पृथुश्रवः नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः नमः कमलनेत्राय कालनेत्राय ते नमः कालनाभनमस्तुभ्यं महानाभनमो नमः वृष्टिमूलमहामूलमूलावासनमोऽस्तु ते धर्मावास जलावास श्रीनिवास नमोऽस्तु ते धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः सेनाध्यक्ष सेना नमस्तुभ्यं कालाध्यक्ष नमोऽस्तु ते गदाधर श्रुतिधर चक्रधारिन् श्रियोधर वनमालाधर हरे नमस्ते धरणीधर आर्चिषेन महासेन नमस्ते स्तु पुरुष्टुत बहुकल्पमहाकल्प नमस्ते कल्पनामुख सर्वात्मन् सर्वगविभो विरिञ्चे श्वेतकेशव नीलरक्तमहानील अनिरुद्ध नमोऽस्तु ते द्वादशात्मककालात्मन् सामात्मन् परमात्मक व्योमकात्मकसुब्रह्मन् भूतात्मक नमोस्तु ते हरिकेशमहाकेश गुडाकेश नमोस्तु ते मुञ्जकेशहृषिकेश सर्वनाथ नमोऽस्तु ते सूक्ष्मस्थूलमहास्थूल महासूक्ष्मशुभङ्कर महा श्वेतपीताम्बरधर नीलवास ते कुशेशय नमस्तेस्तु पद्मेशय प्रीति गोविन्दप्रीतिकर्ता च हंस हंसपीताम्बरप्रिया अधोक्षज नमस्तुभ्यं शिरध्वज जनार्दन वामनाय नमस्तेस्तु नमस्ते, नमस्ते, नमस्ते मधुसूदन सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः नमः सहस्रनेत्राय सोमसूर्यानलेक्षण नमश्चार्थवशिरसे महाशीर्षाय ते नमः नमस्ते धर्मनेत्राय महानेत्राय ते नमः नमः सहस्रपादाय सहस्रभुजमन्यवे नमो यज्ञवराहाय महारूपाय ते नमः नमस्ते विश्वदेवाय विश्वात्मन्विश्वसम्भव विश्वरूपनमस्तेऽस्तु त्वत्तो विश्वमभूदिदं न्यग्रोधस्त्वं महासाखस्त्वं मूलकुसुमार्चितः स्कन्धपत्राङ्कुरलता पल्लवाय नमोऽस्तु ते मूलं ते ब्राह्मणा ब्रह्मन् स्कन्धस्ते क्षत्रियाः प्रभो वैस्याः शाखादलं शूद्रा वनस्पते नमोऽस्तु ते ब्राह्मणाः साग्नयोर्वक्त्राः दोर्दण्डाः सायुधा नृपाः पार्श्वद्विशश्चोर्युगज्जाताः शूद्राश्च पादतः नेत्राद्भानुरभूतुभ्यम् पद्भ्याम्भूः श्रोत्रयोर्दिशः नाभ्याहभूदन्तरिक्षं शशाङ्को मनसस्तव प्राणाद्वायुः समभवत् कामाद्ब्रह्मापितामहः क्रोधात्रिनयनो रुद्रः शीर्ष्णोर्दौः समवर्तत इन्द्राग्निवदनात्तुभ्यं पशवो मलसम्भवा ओषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते पुष्पहास नमस्तेऽस्तु महास नमोस्तु ते ओङ्कारस्त्वं वषट्कारो वौषटत्वं च स्वधासुधा स्वाहाकार नमस्तुभ्यं हंताकार नमोऽस्तु ते सर्वाकारनिराकारवेदाकार नमोऽस्तु ते त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः नमः सहस्रधाराय शतधाराय ते नमः भूर्भुवः स्वः स्वस्वरूपाय गोदायामृतदायिने सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः ब्रह्मे साय नमस्तुभ्यं ब्रह्मादे ब्रह्मरूपधृक् परब्रह्मनमस्तेऽस्तु शब्दब्रह्मनमोऽस्तु ते विद्यास्त्वं वेदरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते होता होमश्च हव्यं च होयमानश्च हव्यवाट् पाता पोता च पूतश्च पावनीयश्च ॐ नमः हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्यज्ञो विश्वधार्यसे शृक्स्रुवौ परधामासे कपालोलुखलोरणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा यज्ञस्त्वं यजमानस्त्वम् ईड्यस्त्वमसि याजकः ज्ञानं ध्येयो ध्यातासि चेश्वरः ध्यानयोगश्च योगे च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते ब्रह्मा होता तथोद्गाता श्यामयूपोथ दक्षिणा दीक्षा त्वं त्वं पुरोडासस् त्वं पशुः पशुवाह्यसे गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निरयनः सहस्रार्केन्दुरूपवान् द्वादशारूथषण्डाभिस्त्रिव्यूहोद्विुगस्तथा कालचक्रो भवानीशो नमस्ते पुरुषोत्तम पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोथ ब्रह्मेशः सूर्यशस्त्वं नमोऽस्तु ते अश्ववक्त्रो महामेधाः शम्भुः शुक्रः प्रभञ्जनः पित्रावरुणमूर्तिस्त्वममूर्तिरनघः परः प्राग्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते महापातकः त्वं उपपातकः तथा अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः फलश्रुतिः इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुने केशवस्याग्रतो गत्वा स्नात्वा तीर्थे उपशान्तस्तथा जातो रुद्रः पापवसात्ततः एतत्पवित्रं त्रिपुरघ्नभासितं पठन्नरो विष्णुपरो महर्षि विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरैः प्रसिद्धैः कुलस्त्य उवाच नमस्तेऽस्तु जगन्नाथ देवदेव नमोऽस्तु ते वासुदेव वासुदेवनमस्तेस्तु बहुरूपनमोस्तु ते एकशृङ्गनमस्तुभ्यं नमस्तुभ्यं ऋषाकपे श्रीनिवास नमस्तेस्तु नमस्ते भूतभावन विश्वक्सेन नमस्तुभ्यं नारायण नमोऽस्तु ते ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोस्तु ते यज्ञध्वज नमस्तुभ्यं धर्मध्वज नमोऽस्तु ते तालध्वज नमस्तेऽस्तु नमस्ते गरुडध्वज वरेण्यविष्णो वैकुण्ठ नमस्ते पुरुषोत्तम नमो जयन्तविजय जयानन्तापराजित कृतावर्त महावर्त महादेव नमोऽस्तु ते अनाद्याद्यन्तमध्यान्त नमस्ते पद्मजाप्रिया पुरञ्जय नमस्तुभ्यं शत्रुञ्जय नमोऽस्तु ते शुभञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय नमस्तुभ्यं शुचिश्रवः पृथुश्रवः नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः नमः कमलनेत्राय कालनेत्राय ते नमः कालनाभनमस्तुभ्यं महानाभ नमो नमः वृष्टिमूलमहामूलमूलावास नमोऽस्तु ते धर्मावास जलावास श्रीनिवास नमोऽस्तु ते धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः सेनाध्यक्ष नमस्तुभ्यं कालाध्यक्ष नमोऽस्तु ते श्रुतिधर चक्रधारिन् श्रियोधर वनमालाधर हरे नमस्ते धरणिधर आर्चिसेन महासेन नमस्ते स्तु पुरुष्टुत महाकल्प नमस्ते कल्पनामुख सर्वात्मन् सर्वगविभो विरिञ्चे श्वेतकेशव नीलरक्तमहानील अनिरुद्ध नमोऽस्तु ते द्वादशात्मककालात्मन् सामात्मन् परमात्मक व्योमकात्मकसुब्रह्मन् भूतात्मक नमोऽस्तु ते हरिकेशमहाकेश गुडाकेश नमोस्तुते ते मुञ्जकेशहृषिकेश सर्वनाथ नमोस्तुते ते सूक्ष्मस्थूलमहास्थूल महासूक्ष्मशुभङ्कर श्वेतपीताम्बरधर नीलवास नमोस्तु ते कुशेशय नमस्तेस्तु पद्मेशय जलेशय गोविन्दप्रीतिकर्ता च हंस अधोक्षज नमस्तुभ्यं शिरध्वज जनार्दन वामनाय नमस्तेस्तु नमस्ते मधुसूदन सहस्रशीर्षाय नमो ब्रह्म ते नमः नमः सहस्रनेत्राय सोमसूर्यानलेक्षण नमश्चार्थवशिरसे महाशीर्षाय ते नमः नमस्ते धर्मनेत्राय महानेत्राय ते नमः नमः सहस्रपादाय सहस्रभुजमन्यवे नमो यज्ञवराहाय महारूपाय ते नमः नमस्ते विश्वदेवाय विश्वात्मन्विश्वसम्भव विश्वरूप नमस्ते स्तु त्वत्तो विश्वमभूदिदं न्यग्रोधस्त्वं त्वं मूलकुसुमार्चितः स्कन्धपत्राङ्कुरलता पल्लवाय नमोऽस्तु ते मूलं ते ब्राह्मणा ब्रह्मन् स्कन्धस्ते क्षत्रियाः प्रभो वैस्याः शाखादलं शूद्रा वनस्पते नमोऽस्तु ब्राह्मणाः साग्नयोर्वक्त्राः दोर्दण्डाः सा युधा नृपाः पार्शाद्दिशश्चोर्युगज्जाताः शूद्राश्चपादतः नेत्राद्भानुरभूतुभ्यं पद्भ्याम्भूः श्रोत्रयोर्दिशः नाभ्या ह्यभूदन्तरिक्षं शशाङ्को मनसस्तव प्राणाद्वायुः समभवत् कामाद्ब्रह्मापितामहः क्रोधात्रिनयनो रुद्रः शीर्ष्णोर्दौः समवर्तत इन्द्राग्निवदनात्तुभ्यं पशवो मलसम्भवा ओषध्यो रोम विराजस्त्वं नमोऽस्तु ते पुष्पहास नमस्तेऽस्तु नमोऽस्तु ते ओङ्कारस्त्वं वौसटत्वं च स्वधासुधा स्वाहाकारनमस्तुभ्यं हन्ताकार नमोऽस्तु ते सर्वाकारनिराकारवेदाकार नमोऽस्तु ते त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः नमः सहस्रधाराय शतधाराय ते नमः भूर्भुवः स्वस्वरूपाय गोदाय मृतदायिने सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः ब्रह्मेशाय नमस्तुभ्यं ब्रह्मादे ब्रह्मरूपधृक् परब्रह्म नमस्तेस्तु शब्दब्रह्म नमोऽस्तु ते विद्यास्त्वं वेदरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते होता होमश्च हव्यं च होयमानश्च हव्यवाट् पाता पोता च पूतश्च पावनीयश्च ॐ नमः हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्यज्ञो विश्वधार्यसे शृक्ष्रुवौ परधामासे कपालोलुखलो रणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा यज्ञस्त्वं यजमानस्त्वम् ईड्यस्त्वमसि याजकः ज्ञाताज्ञेयस्तथा ज्ञानं ध्येयो ध्यातासि चेश्वरः ध्यानयोगश्च योगे च गतिर्मोक्षो धृतिः सुखम् योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते ब्रह्मा होता तथोद्गाता श्यामयूपोऽथ दक्षिणा दीक्षा त्वं त्वं पुरोदासस् पशुः पशुवाह्यसे गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निरयनः सहस्रार्केन्दुरूपवान् द्वादशारोथ त्रिव्यूहो द्वियुगस्तथा कालचक्रो भवानीशो नमस्ते पुरुषोत्तम पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोऽथ ब्रह्मेशः सूर्यशस्त्वं नमोऽस्तु ते अश्ववक्त्रो महामेधाः शम्भुशुक्रः प्रभञ्जनः पित्रावरुणमूर्तिस्त्वमूर्तिरनघः परः प्राग्वंशकायो भूतादिर्महाभूतोच्युतोजः त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते महापातकः त्वं च उपपातकः तथा अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः फलश्रुतिः इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितम् वाराणस्यां पुरा मुने केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके उपशान्तस्तथा जातो रुद्रः पापवसात्ततः एतत्पवित्रं त्रिपुरघ्नभासितं पठन्नरो विष्णुपरो महर्षि विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरैः प्रसिद्धैः पुलस्त्य उवाच नमस्तेस्तु जगन्नाथ देवदेवनमोऽस्तु ते वासुदेवनमस्तेस्तु बहुरूपनमोऽस्तु ते एकशृङ्गनमस्तुभ्यं नमस्तुभ्यं ऋषाकपे श्रीनिवास नमस्तेस्तु नमस्ते भूतभावना विश्वक्सेन नमस्तुभ्यं नारायण नमोस्तु ते ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोस्तु ते यज्ञध्वज नमस्तुभ्यं धर्मध्वज नमोस्तु ते तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज वरेण्यविष्णो वैकुण्ठ नमस्ते पुरुषोत्तम नमो जयन्त विजय कृतावर्त महावर्त महादेव नमोऽस्तु ते अनाद्याद्यन्तमध्यान्त नमस्ते पद्मजाप्रिया पुरञ्जय नमस्तुभ्यं शत्रुञ्जय नमोऽस्तु ते शुभञ्जय नमस्तेऽस्तु नमस्तेस्तु धनञ्जय सृष्टिगर्भनमस्तुभ्यं शुचिश्रवः पृथुश्रवः नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः नमः कमलनेत्राय कालनेत्राय ते नमः कालनाभनमस्तुभ्यं महानाभनमो नमः वृष्टिमूलमहामूलमूलावास नमोऽस्तु ते धर्मावास जलावास श्रीनिवास नमोऽस्तु ते धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः सेनाध्यक्ष सेना नमस्तुभ्यं कालाध्यक्ष नमोऽस्तु ते गदाधर श्रुतिधर चक्रधारिन् श्रियोधर वनमालाधर हरे नमस्ते धरणीधर आर्चिषेन महासेन नमस्ते स्तु पुरुष्टुता बहुकल्पमहाकल्प नमस्ते कल्पनामुख सर्वात्मन् सर्वगविभो विरिञ्चे श्वेतकेशव नीलरक्तमहानील अनिरुद्धनमोऽस्तु ते द्वादशात्मककालात्मन् सामात्मन् परमात्मक व्योमकात्मकसुब्रह्मन् भूतात्मक नमोऽस्तु ते हरिकेशमहाकेशगुडाकेश नमोस्तु ते मुञ्जकेशहृषिकेश सर्वनाथ नमोस्तु ते सूक्ष्मस्थूल महास्थूल महासूक्ष्मशुभङ्कर श्वेतपीताम्बरधर नीलवासनमोऽस्तु ते कुशेशय नमस्तेस्तु पद्मेशय जलेशय गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिया अधोक्षज नमस्तुभ्यं शिरध्वज जनार्दन वामनाय नमस्तेस्तु नमस्ते, नमस्ते, नमस्ते मधुसूदन सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः नमः नमाह सहस्रनेत्राय सोमसूर्यानलेक्षण नमश्चार्थवशिरसे महाशीर्षाय ते नमः नमस्ते धर्मनेत्राय महानेत्राय ते नमः नमः नमाह सहस्रपादाय सहस्रभुजमन्यवे नमो यज्ञवराहाय महारूपाय ते नमः नमस्ते विश्वदेवाय विश्वात्मन्विश्वसम्भव विश्वरूप नमस्तेस्तु त्वत्तो विश्वमभूदिदं न्यग्रोधस्त्वं त्वं मूलकुसुमार्चितः स्कन्धपत्राङ्कुरलता पल्लवाय नमोऽस्तु ते मूलं ते ब्राह्मणा ब्रह्मन् स्कन्धस्ते क्षत्रियाः प्रभो वैश्याः शाखादलं शूद्रा वनस्पते नमोऽस्तु ते ब्राह्मणाः साग्नयोर्वक्त्राः दोर्दण्डाः सायुधा नृपाः पार्श्वद्विशश्चोर्युगज्जाताः शूद्राश्चपादतः नेत्राद्भानुरभूतुभ्यं पद्भ्याम्भुः श्रोत्रयोर्दिशः नाभ्या ह्यभूदन्तरिक्षं शशाङ्को मनसस्तव प्राणाद्वायुः समभवत् कामाद्ब्रह्मापितामहः क्रोधात्रिनयनो रुद्रः शीर्ष्णोर्दौः समवर्तत इन्द्राग्निवदनात् पशवोमलसम्भवा ओषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते पुष्पहास नमस्तेऽस्तु महाहास ते ओङ्कारस्त्वं वषट्कारो वौषटत्वं च स्वधासुधा स्वाहाकार नमस्तुभ्यं हन्ताकार ते सर्वाकारनिराकार वेदाकारनमोऽस्तु वेदा ते त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः नमः सहस्रधाराय शतधाराय ते नमः भूर्भुवः स्वस्वरूपाय गोदायामृतदायिने सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः ब्रह्मेशाय नमस्तुभ्यं ब्रह्मादे ब्रह्मरूपधृक् परब्रह्म परब्रह्मनमस्तेऽस्तु शब्दब्रह्मनमोऽस्तु ते विद्यास्त्वं वेदरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते होताहोमश्च ह्यं च पूयमानश्च हव्यवाट् पाता पोता च पूतश्च पावनीयश्च ॐ नमः हन्ता चा हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्यज्ञो विश्वधार्यसे शृक्स्रुवौ परधामासे कपालोलुखलोरणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा यज्ञस्त्वं यजमानस्त्वम् ईड्यस्त्वमसि याजकः ज्ञाता ज्ञानं ध्येयो ध्यातासि चेश्वरः ध्यानयोगश्च योगे च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते ब्रह्मा होता तथोद्गाता श्यामयूपोथ दक्षिणा दीक्षा त्वं त्वं पुरोडासस् त्वं पशुः पशुवाह्यसी गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निरयनः सहस्रार्केन्दुरूपवान् द्वादशारूथषण्डाभिस्त्रिव्यूहोद्विुगस्तथा कालचक्रो भवानीसो नमस्ते पुरुषोत्तम पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोथ ब्रह्मेशः सूर्यशस्त्वं नमोऽस्तु ते अश्ववक्त्रो महामेधा शम्भुः शुक्रः प्रभञ्जनः पित्रावरुणमूर्तिस्त्वममूर्तिरनघः परः प्राग्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते महापातकः त्वं उपपातकः तथा अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः फलश्रुतिः इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुने केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके उपशान्तस्तथा जातो रुद्र पाप वसा तत एत पठन भाषि पठन्न विष्णुपर्षि विमुक्त पापो हूपशातमूर्तिपूज्य देवर प्रसिद्ध श्रीवामन महापुराणे पाप प्रशमन स्त्रोत्र संपूर्ण उत्पन्न एकादशी के दिन इस स्तोत्र का पाठ श्रवण कर लेने मात्र से समस्त संकट एवं विघ्न दूर हो जाते हैं घर में सुख शांति समृद्धि आती है आप पाठ अवश्य श्रवण करें यदि इसी प्रकार के आप वीडियो देखना चाहते हैं तो चैनल को जरूर से जरूर सब्सक्राइब करें वीडियो शेयर करें लाइक करें आगामी वीडियो की सूचना पाने के लिए आइकन के बटन को अवश्य दबाएं मिलते हैं इसी प्रकार के वीडियो के साथ हर हर महादेव